वेद्यो वैद्यस् सदा योगी सदा extended yogi extended सदा योगी वेद्यो वैद्यः सदा योगी वीरः वीरः माधवो फर्स्ट इज माधवो मधुसूदन मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो अतीन्द्रियो महामायो अतीन्द्रियो महामायो महोत्साहो महोत्साहो महाबलः HA is emphasized महाबलः all the other air low sounding वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः श्लोक वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः